महोदय सुडावत् महोदय आदरणीय प्रोफेसर अरविंद शर्मा महाभागाः स्वामिनः अन्य वक्तारश्च श्रोतारश्च सर्वेभ्यो नव सादरं वन्दनानि। भूयान् प्रमोदः मम जायते यत् अस्मिन् अष्टमे वार्षिके संस्कृतसम्मेलने भागी अस्मि। प्राचार्याणाम् अरविन्दशर्मा महाभागानां महता प्रयासेन इदम् उत्तमं प्रभावकरं प्रेरणादायकं कार्यम् अष्टवर्षेभ्यः अत्र प्रचलन् अस्ति। ईश्वरानुग्रहेण इदं वर्धतामिति मे अभिलाषा। अद्य मेलनेऽस्मिन् मोक्षाः इति शीर्षकम् आधार्य मया कतिचन विषयाः प्रतिपाद्यन्ते। मोक्षः इत्येव एकवचने अस्य प्रयोगः क्रियते वास्तविके, तर्हि मया किमर्थं बहुवचनेन मोक्षाः इति प्रयुज्यते इति संशयः अवश्यम् उद्भवेत्। यद्यपि मनुष्यस्य जीवनलक्ष्यं मोक्षः एकवचने, तथापि अस्य नैका व्याख्या नैकः मार्गः। लोके विद्यमानेषु मतेषु धर्मेषु च तेषां भिन्नेषु संप्रदायेषु मोक्षः इति कापि स्थितिः वर्तते एव, किन्तु बहुभेदाः विद्यन्ते च। बहुत्र मोक्षस्य व्यावर्तक निषेधकाधिकारः एक्स्क्लूसिविटी वर्तते। एतदपि आरम्भे उपस्थापनसमये एव वदामि। अद्य प्रातः एव रामकृष्णभट्टवर्येण एतद्विषये श्रुतिस्मृतिवाक्यैः विषयः प्रतिपादितः, परन्तु मयापि यद्यपि विषयः स एव अत्र अद्य प्रतिपाद्यते, तथापि लौकिकरीत्या मम अभिप्रायान् अहम् अत्र निवेदयामि। तर्हि मोक्षः इति वस्तोः एवं प्रकारेण भिन्नाः निर्देशाः वर्तन्ते इति कृत्वा मया मोक्षाः इति शीर्षकं चितम्। अस्तु, अलम् उपस्थापनेन आदौ सनातनधर्मस्य विविधदर्शनैः मोक्षस्य विषये किं सूच्यते इति वीक्षामः। मानवजीवनस्य मुख्यं प्रमाणं च लक्ष्यं तु मोक्षः अथवा मुक्तिः अथवा कैवल्यं समाधिः इति भिन्नपदानि सन्ति तत्र। इत्युक्ते संसारसागरात् कर्मपाशात् पुनर्जन्मनः विमोचनम्। इह प्रत्यक्षजीवितस्य लोकात् तस्य सम्बद्ध मूर्तामूर्त सचेतन वस्तुभ्यः पारङ्गमनम्, आत्मानुभूतिः, पुरुषार्थाः इति चत्वारः विषयाः अर्थ काम धर्म मोक्ष चतुर्लक्ष्याणि। मानवः बहुशः गृहस्थाश्रमपर्यन्तम् अर्थकामयोः अनुष्ठानं कुर्यात्। धर्मस्य आचरणं तु सर्वदा अनिवार्यमेव, किन्तु मृत्युना केशः एव धर्मम् आचरेत् इति लोकोक्तिः। तथापि वानप्रस्थे सन्यासाश्रमे तस्य प्राधान्यं सामान्यतः मनुष्यैः आचर्यते। अनेन अन्ततो गत्वा एकस्मिन् जीवने अथवा कर्मणां फलमाधार्य कतिपयानां पुनर्जन्मभ्यः अनन्तरं मोक्षः प्राप्नुयात्। सनातनधर्मे चतुर्भिः आध्यात्मिकमार्गैः मोक्षस्य प्राप्तिः शक्या। परार्थ स्वलाभभाव रहित कर्मण मार्गः कर्मयोगमार्गः, भगवती ऐक्यप्रेम्णा भक्तियोगमार्गः, आध्यात्मिकसाधनेन आत्मानुभूत्या ज्ञानयोगः, अनन्तरं ध्यानेन समाप्तिप्राप्तिः, तदनन्तरम् अन्येषां साहाय्यं जीवनमुक्तिस्थाने स्थित्वा राजयोगमार्गः इति मार्गाः सन्ति। विविधानि दर्शनानि एतदाधार्य एव मोक्षार्थं मार्गं दर्शयन्ति। कणादेन प्रतिपादिते वैशेषिकदर्शने अपरञ्च गौतममुनिना रचितेन ज्ञानदर्शने च ज्ञानमार्गेण एव मोक्षः मुक्तिः निरूप्यते। कपिलाचार्यस्य सांख्यदर्शनं प्रकृतिः पुरुषः चेति
मूलतत्त्वद्वयेन ज्ञानमार्गस्य प्रामाण्यं दर्शयति। पतञ्जलिना रचितैः योगसूत्रे अष्टाङ्गैः कैवल्यस्य इत्युक्ते मोक्षस्य कृते राजयोगमार्गः दृश्यते। वेदस्य कर्मकाण्डस्य प्रामाण्यम् अधिकृत्य पूर्वमीमांसादर्शनस्य प्रवर्तकेन जैमिनिना कर्मयोगमार्गस्य प्राधान्यं तत्र दर्श्यते। उत्तरमीमांसा अथवा वेदान्तदर्शने उपनिषदाम् आधारेण विविधसम्प्रदायानां भिन्नैः आचार्यैः स्वचिन्तनानुगुणं मोक्षार्थं मार्गाः दर्शिताः। आदिशङ्करात् प्रवृत्ते अद्वैतसम्प्रदाये तु ज्ञानयोगमार्गम् आधार्य आध्यात्मिकज्ञानेन आत्मानुभूत्या आत्मा जगत्व्यापिनी ब्रह्मणि आश्रिता यदा भवति तदा सः कर्मपाशात् पुनर्जन्मनः विमुक्तिं प्राप्य मोक्षं गच्छति। यद्यपि अत्र ज्ञानयोगस्य एव प्राधान्यं तथापि आरम्भस्तरे तु भक्तियोगस्य आचरणस्य औचित्यमपि आदिशङ्करस्य स्तोत्ररचनेन ज्ञायते। रामानुजाचार्येण प्रतिपादिते विशिष्टाद्वैत संप्रदाये ब्रह्मणि चित् अचित् ईश्वरः इति त्रयः अन्तर्भूताः। भगवतः नारायणस्य भक्त्या नारायणे भक्त्या तस्य अनुग्रहेण न तु केवलं स्वप्रयत्नैः मोक्षः प्राप्यते इति। माध्वाचार्यस्य द्वैतसम्प्रदाये ईश्वरात् भिन्नम् इदं जगत्, अतः आत्मनः ईश्वरस्य भेदो वर्तते इति ज्ञानेन ईश्वरभक्त्या शरणागत्या ईश्वरेण सह सम्बन्धः ईश्वरे आत्मनः ऐक्यम्। बौद्धदर्शने नास्तिकदर्शनं वर्तते। बौद्धदर्शने निर्वाणः इति अवस्था एव मोक्षः, यत्र चेतः कामक्रोधक्लेशादिभिः रहितं भवेत्। यावत्पर्यन्तं चेतसि रागद्वेषलोभद्वेषादयः वर्तते संसारे पुनर्जन्म प्राप्स्यते एव, दुःखमपि अनुभूयते। एतेभ्यः विमुक्तिं प्राप्य बुधः भूत्वा निर्वाणं शक्यम्। जैनदर्शने स्याद्वादेन लौकिकानुभवेन सम्यक् दर्शनं, सम्यक् ज्ञानं, सम्यक् चारित्र्यम् इति रत्नत्रयेण नीतिपथे जीवनं यापयित्वा प्रवृत्तिमार्गात् विमुखाः सन्तः निवृत्तिमार्गे उन्मुखाः भूत्वा संसारबन्धात् कर्मसङ्गात् बहिरागत्य एव मोक्षः प्राप्यते इति निरूपितमस्ति। क्रिस्तवधर्मे कर्ता ईश्वरः यः परमः अतिश्रेष्ठः अनन्तः च इति तस्य सृष्टिः द्वौ अपि पृथक् एव स्तः। सृष्टिः स्वातन्त्र्यतया कर्तुः अर्थात् ईश्वरस्य नियमानाम् अनुष्ठानम् आज्ञानुवर्तनं वा निराकरणं कर्तुं शक्नोति। अनुष्ठानेन ईश्वरानुग्रहः सम्बन्धः, निराकरणेन दण्डः। मानवजात्याः मातापितरौ एवं निराकरणेन पापिनो भूत्वा स्वर्गात् इहलोके पतितौ। तर्हि अस्मिन् लोके ये केऽपि जायन्ते ते सर्वे एतत् पापं पैतृकेन प्राप्नुवन्ति। तर्हि मोक्षः तु केवलं नियमपालनेन च कर्तुः पुत्रस्य येशुक्रिस्तोः त्यागे विश्वासानुष्ठानेन अन्तिमनिर्णयदिने फाइनल जजमेंट डे एवं प्रकारेण एव मोक्षप्राप्तिः। तेन स्वर्गे सुखेन ईश्वरेण सह जीवनम् अथवा निराकरणेन तु शाश्वतकालं नरकलोके पीडानुभवः। अत्रापि विविधाः सम्प्रदायाः वर्तन्ते एव, यत्र कश्चित् लघुभेदः स्यात्। इस्लां धर्मे मोक्षः इत्युक्ते स्वर्गप्रवेशः। तदर्थं मुख्यः नियमः केवलम् एकस्मिन् ईश्वरे अल्लाह नाम्ना तस्य सन्देशेषु विश्वासः, अन्येषां निराकरणम् अपि तत्र
मुख्यम्। अपि च मोहम्मदः एव तस्य अन्तिमः दूतः इति अङ्गीकारः। एतद् विना कस्यापि मोक्षः न स्यात्। मनुष्यः तस्य पापान् निवारयितुम् ईश्वरस्य क्षमां याचेत च अनुशोचयेत्, रिपेण्टेन्स्। अपि च पञ्चमुख्यतत्त्वानां पालनं जीवने कुर्यात्। इस्लां मतानुसारं प्रथमः नियमः केवलम् अल्लाह इति ईश्वरस्य आराधनाधिकारः। मोहम्मदः तस्य अन्तिमः ईश्वरदूतः इति प्रमाणितव्यं जनैः। अनिवार्येण अनिच्छेदेन निर्दोषेण सामूहिकः स्तवः, दैन्येभ्यः दरिद्रेभ्यः दानं, मेक्कां प्रति हज् यात्रा जीवने एकं वारं यावत्, रमदान् मासे उपवास व्रतानुष्ठानं। तर्हि एते नियमाः यदि पाल्यन्ते तर्हि तेषां स्वर्गप्रवेशः स्यात् इति तत्र मोक्षस्य विषये उक्तः विषयः। एवं भिन्नेषु मतेषु मोक्षः केन मार्गेण कथं प्राप्तव्यः इति सूचितः अस्ति। तेषु बहु भेदाः वर्तन्ते, भवन्तः इदानीं श्रुतवन्तः। कतिचन तु एतदपि सूचयन्ति यत् तेषाम् एव प्रामाण्यम्, अनन्यसामान्यता, एक्स्क्लूसिविटी वर्तते एव इति। तेषामेव अधिकारः, अन्येषाम् अधिकारः एव नास्ति इति। तर्हि एवं परस्परनिषेधक म्यूचुवली एक्स्क्लूसिव् स्थितौ एकः महान् क्लेशः उद्भवेत्। एकस्य मार्गस्य आचरणेन अन्यस्य निराकरणं तु विवक्षितं भवति, इम्प्लैड्। यद्यपि एकस्य आचरणेन मोक्षः शक्यः, विवक्षितेन निराकरणेन मोक्षात् व्यावर्तनम्, एक्स्क्लूषन् अपि स्वयमेव स्यात् इति। इत्युक्ते एकस्य यदि सर्वेषु मार्गेषु तेषां प्रामाण्यं वर्तते इति वयम् अङ्गीकुर्मः तर्हि एकेन मार्गेण वयं गच्छामः, तस्य प्राप्तिः यत्किमपि अस्ति तद् अन्यमार्गस्य नियमानुसारं तस्य एक्स्क्लूसिविटी अपि भवति, तदपि सत्यं तद् असत्यम् इत्यपि तत्र भवति। तर्हि एतस्मिन् वादे सत्यं तु अङ्गीकरणीयमेव। तर्हि मनुष्यस्य जीवने मोक्षः अशक्यः किम्? अथवा विश्वासस्य आचरणस्य फलस्य शक्तिः निराकरणस्य दण्डस्य अपेक्षया बलवत्तरा इति अनुमातव्यं वा? इत्युक्ते विश्वासेन वयं यत्किमपि फलं प्राप्नुमः, तत् निराकरणेन दण्डः यत्किमपि भवति इति अपरः यत्किमपि विश्वासः अस्ति, तस्य अपेक्षया अस्य शक्तिः अधिकः अस्ति चेत् तर्हि मोक्षः शक्यः। अस्य उभयसम्भवस्य डैलमा समाधानम् अस्ति किं? तर्हि तत् किम् इति उक्त्वा अत्र चर्चारूपेण तस्य उत्तरं वयम् अवगन्तुं शक्नुमः इति अहं विरमामि। मतपरिवर्तनं भवति चेत्? उत्तमः प्रश्नः। तर्हि मतपरिवर्तनं भवति चेत् तर्हि मतपरिवर्तनं भवति तर्हि अपि एकस्मिन् मते ये नियमाः सन्ति, अन्यस्मिन् मते तेषां नियमानां सूपर्सेट् वर्तते, तर्हि मोक्षः शक्यः। परन्तु द्वयोः मतयोः इंटरसेक्शन अथवा ओवरलैपिंग केवलं कतिचन अस्ति, परन्तु तद् विहाय अन्य विषयाः सन्ति। तर्हि तत्र कदाचन एतद् न भवितुम् अर्हति एव। केवलम् अहम् अत्र गणितशास्त्रस्य नियमानुसारं वदामि। तर्हि कस्य मतस्य प्रामाण्यं वर्तते? तद् केन आम् अंगीकरोमि? वादेन, द्वयोः मध्ये वादेन यदा पराजयः एकेन अंगीक्रियते तर्हि मतपरिवर्तनं शक्यं। परन्तु कोऽपि इदानीं पराजयः तु न अंगीकुर्यात्, तर्हि कस्य प्रामाण्यम् इति वयं कथं वक्तुं शक्नुमः तस्यां स्थितौ? तर्हि सर्वे तु स्वयं तेषां यः कोऽपि मार्गः चितः अस्ति तेन प्रकारेण गच्छन्ति, परन्तु यतोहि दर्शनसागरे दार्शनिकाः
प्रामाण्यम् अङ्गीकुर्वन्ति वेदस्य। वेदस्य प्रामाण्याभावात् किमपि न कथयन्ति। यथा सांख्यो वा मीमांसको वा बौद्धो वा जैनो वा तेऽपि वेदप्रामाण्यमपि जैनमते बौद्धाः बौद्धाः तु वेदप्रामाण्यं न अङ्गीकुर्वन्ति एव। वेदप्रामाण्यं मोक्षविषये ते प्रामाण्यं न अङ्गीकुर्वन्ति, परन्तु साधनार्थं वेदम् अङ्गीकुर्वन्ति। बुद्धः वेदस्य विरोधी इति नास्ति, वेदस्य विरोधी इति नास्ति, सः वेदम् अपि उल्लिखति, साधनार्थं सः उल्लिखति, सः वेदस्य विरोधी इति नास्ति। सांख्याः अपि वेदप्रामाण्यं स्वीकुर्वन्ति, गाणपत्याः ये च अन्याः दार्शनिकाः न्यायवैशेषिकाः पूर्वोत्तर ते सर्वे वेदस्य प्रामाण्यम् अङ्गीकुर्वन्ति। अतः वेदप्रामाण्यं ये च अङ्गीकुर्वन्ति तेषां या शैली वर्तते सा शैली अनुसर्तव्या। अस्तु, एकः गणः वेदप्रामाण्यम् एकेपि अनुसरन्ति, एकः गणः। तर्हि इदानीं न केवलं भारतीयदर्शनानां विषये, इदानीम् अभारतीयानां विषये अपि अत्र द्रष्टव्यं किल। तत्र क्रिस्तवधर्मः अथवा इस्लां धर्मः अस्ति। प्रथमतया मोक्षस्य विषये एव भिन्नता। मोक्ष साल्वेशन् इति तत्र कदाचन उक्तिः अथवा रिपेण्टेन्स् इति अथवा रिडम्पशन् इति अस्ति एव, परन्तु तेषां तु वेदस्य विषये ज्ञानमपि नास्ति, परन्तु तत्रापि मानवाः एव सन्ति। ते भ्रष्टाः मानवाः वा? अस्माकं प्रायः मत्या ते भ्रष्टाः, परन्तु तेषां मत्या वयं भ्रष्टाः। तेषां चिन्तने मोक्षस्य चिन्तनं नास्ति, तेषां स्वर्गप्राप्तिपर्यन्तमेव चिन्तनमेव। तदेव मोक्षः इति तैः निर्देशः दत्तः। किञ्चित् वक्तव्यं भवति यत्र यथा भारते भक्त्या शिवभक्तः शिवलोकं गच्छति, विष्णुभक्तः वैकुण्ठं गच्छति, चिरस्थायी भवति तत्र गत्वा। न तद् कर्मजः, न कर्मजं फलमस्ति, तद् भक्तिजमस्ति, तद्गमनं भक्तिजमस्ति वैकुण्ठे अथवा शिवलोके। तस्मात् न पतनं भवति। तस्मात् सा कल्पना समतामर्हति इस्लामी पश्चात् ख्रिस्तीय दर्शनेन, यत् तत्रापि स्वर्गः इति हेवेन् इति मुख्याक्षरेण अकारः, न अल्पाक्षरेण। तस्मात् पतनं नास्ति, मुख्याकारेण एव लिख्यते, अल्पाक्षरेण अस्ति पतनं। तर्हि यद् भवता अत्र निगद्यते तत् समीचीनमस्ति। एतस्तु एवं तुलना शक्यते, यथा शिवलोकः तथैव तेषाम् ईश्वरलोकः अन्नालोकः यत्किञ्चित् विभागयति। तेषां पुनर्जन्मनि विश्वासः नास्ति। तेषां पुनर्जन्मनि विश्वासः नास्ति। तत्र तैः किम् उच्यते? वशिष्ठाद्वैत चातुर्वर्ण्य मोक्षवर्णम् सायुज्य सालोक्य मुक्ति, सामीप्य मुक्ति, सारूप्य मुक्ति, सायुज्य मुक्ति। वेदांत सांकर भाष्य भिन्न, सांकर भाष्य निर्विचार्य। परन्तु अत्र ये जनाः तेषां मार्गे तेषां विश्वासानुसारम् अथवा श्रद्धानुसारं तेषां ये केऽपि तत्र गुरवः सन्ति, तेन मार्गेण ते गच्छन्ति, अन्यं किमपि न जानन्ति, तर्हि तत्रैव तेषां प्रामाण्यम् अङ्गीक्रियते। तैः किल इदानीं वेदस्य विषये तेषां ज्ञानं किमपि नास्ति, परन्तु यत् आचार्यैः उक्तं तथैव तत्र तेषां भक्तिमार्गः तु वर्तते। भक्तिमार्गः वर्तते, एतदपि तत्र उच्यते यत् पुनर्जन्म नास्ति इति तैः उच्यते, परन्तु पुनर्जन्म नास्ति इत्युक्ते आत्मानः इहलोके मृत्योः अनन्तरं सञ्चरन्ति। यथा अन्तिमनिर्णयदिनं फैनल् जड्ज्मेण्ट् डे आगच्छति, तदा
ईश्वरेण सर्वेषां परिशीलनं कृत्वा यैः नियमपालनं कृतं तेषाम् उद्धरणं भवति, ते स्वर्गलोकं गच्छन्ति, अन्ये सर्वे अत्र एव अथवा नरकलोके शाश्वतकालं तिष्ठन्ति इति तेषां तत्र तत्त्वं। शाश्वततया क्रिस्तवधर्मस्य तदे कथं मोक्षम् इति वदति। केचन जनानां शाश्वतं नरकं, केचन जनानां शाश्वतं स्वर्गम् इत्युक्ते मोक्षं कुतः? तर्हि मोक्षः तु तत्र इदं स्वर्गम् एकेपि गच्छन्ति तैः मोक्षः प्राप्यते। तर्हि तत्र तेषां तदपि अस्ति। तर्हि सर्वेषां मोक्षाधिकारः वर्तते वा इत्यपि प्रश्नः अस्ति इत्येव अस्माकं विचारः। अस्माकं विचारः किम्? अस्माकं दर्शने तथा उक्तम् अस्ति, परन्तु अन्ये कतिचन तत् न अङ्गीकुर्वन्ति। सर्वेषां किमर्थं तैः एतद् नियमपालनं न क्रियते तर्हि तत्र मोक्षः नास्ति इति तेषां विचारः। स्वधर्म बाह्ये मोक्ष अस्ति न वा? अयं प्रश्नः सर्। तदस्ति वा न? तर्हि अथवा केवलम् इदानीं पुनः गणितशास्त्रमाध्यमेन अहं वदामि, तत्र एतद् सम्भवतः भवितुमर्हति वा। इदानीं पञ्चमताः सन्ति इति वयं कुर्मः। तत्र केवलम् एकस्मिन् मतानुसारं तत्र वर्तते मोक्षः इति वयं यदि केवलम् इदानीम् उदाहरणार्थं वयं स्वीकुर्मः, तर्हि तत्र गणितशास्त्रे प्राबबिलिटी इति एकमस्ति, सम्भावना। 1/5 तत्र मोक्षस्य प्राप्ते 20% चान्स्। तर्हि 20% जनैः मोक्षः शक्यः, परन्तु पुनर्जन्म तु भवति सर्वेषाम् इति यदि तत्र विश्वासः वर्तते तर्हि पुनर्जन्मनि प्रायः यः मार्गः मोक्षं नयेत् तस्मिन् मार्गे तस्य जन्म भूत्वा अतः तस्य विश्वास परिवर्तनं जायेत इति वयं कुर्मः। तर्हि तत्र प्राबबिलिटी पुनः किं भवति? 1/5 टाइम्स् 1/5, तर्हि 1/25 तत्र भवितुमर्हति। तर्हि अन्येषां कतिचन अतः पुनर्जन्म तर्हि तत्र प्राबबिलिटी न्यूनम् एव जायमानं भविष्यति। भवितुम् अर्हदस्ति। इदानीं शङ्कराचार्यैः अपि उक्तमस्ति, विवेकचूडामणि प्रथमश्लोके उक्तम्, बहूनां जन्मनाम् अन्ते एव सः एतत् प्राप्नोति। पुरुषत्वं, मुमुक्षुत्वं, महापुरुषसंश्रयः इति प्राप्तुमपि पुण्यं करणीयमस्ति। एतत् एकस्मिन् दिने सम्भवति नास्ति। अत्रापि अस्ति किल, अत्रत्यपि ज्ञाने इदानीं सर्वे सैन्टिस्ट् न भवन्ति अथवा सर्वे अन्यत् किमपि न प्राप्नुवन्ति। एक जीवनस्य एक लक्ष्यम् इति यत् अस्ति तद् एवं होल्सेल् बिस्नेस् न। तद् अहं चिन्तयामि मोक्षं तु भवति न भवति इति नास्ति। अस्माकं शास्त्रानुसृतम् इत्युक्ते तत्र केवलम् इदानीं हिन्दू इति यद् वदति तदिति न, तत्रापि गाणपत्यं, शैवं, भिन्नभिन्नमतानि तत्रापि आसन्, किन्तु मतं भिन्नमस्ति, धर्मः तु भिन्नमस्ति। अङ्गीकरोमि। इदानीं तत्रैव शैव मतवादिनः तेषां इत्युक्ते वीरशैवाः इति केऽपि सन्ति, तेषां मोक्षः तु केवलं शिवलोकप्राप्तिः। तत् सत्यं, किन्तु पश्यतु मोक्षमिति यः सङ्कल्पः अस्ति, इदानीं शैवानां वा अथवा वैष्णवानां वा तेषां सम्यक् अथवा असम्यक् अथवा क्రైస్తवानां मुसल्मान् जनानां सम्यक् असम्यक् इति अहं न वदामि, किन्तु तत्र मोक्षम् इति यः सङ्कल्पः अस्ति सः सङ्कल्पः इदानीं सर्वैः प्राप्तुं शक्यते। इत्युक्ते तद् धर्मस्य आचरणेन प्राप्नोति इति अस्ति। धर्माचरणं, धर्मः इत्युक्ते सर्वेषां समानः एव धर्मः। सर्वेषां समानः इति कथं भवति? किमर्थं चेत् इदानीं क्षत्रियधर्मः भिन्नः वर्तते, अन्यजनानां धर्मः भिन्नः वर्तते, तत्रापि भेदः, आचारेषु भेदः भवति, किन्तु धर्मचिन्तने तत् समानता भवति। स्वधर्मः इति भवति, स्वधर्मः तु भवति एव। तत्र कः भेदः? अदौ वर्णाश्रम अधीनः अपरः, पश्चात् सामान्य धर्म अथवा साधारण धर्म अथवा सामासिक धर्म अथवा सनातन धर्म,
द्वारा प्रयोगः तत्र यत्र अहिंसा सत्यमक्रोधः इत्यादि तर्हि तदवलम्ब्य केनापि मानवेन यथा भवता इदानीं धर्मलक्षणं वदति महोदयेन उक्तम् इदानीं भिन्नभिन्नलक्षणानि सन्ति धारणात् धर्ममित्याहुः अथवा धृतिक्षमा तमोस्तेयं शौचम् इन्द्रियनिग्रहं धीर्विद्या सत्यमक्रोधं दशकं धर्मलक्षणं किमपि नियमं स्वीकरोतु अथवा धर्मो रक्षति रक्षितः केनापि मार्गेण वयं धर्मपदं स्वीकरोतु तद् तस्मिन् धर्मणि जीवनं कुर्वन्ति तस्य अनुसरणं कुर्वन्ति चेत् मोक्षं भवति तर्हि तत्र तद् भक्तिमार्गः वा ज्ञानमार्गः वा कर्ममार्गः वा किमपि न भवति सर्वसहायं भवति सहायं भवति परन्तु इदानीं मार्गेषु एकेपि इदानीं सम्प्रदाये भक्तिमार्गः वा कर्मयोगमार्गः वा इति एव चतुर्विधाः मार्गाः सन्ति एतत्तु तद् अतिरिच्य अपरः मार्गः इति इदानीम् उच्यते मार्गः इत्युक्ते इदानीं पश्यतु तत्र चतुर्षु मार्गेषु अपि भक्ति कर्म सर्वमपि सर्वत्रापि आगच्छति इदानीं कर्मकारणेन तदेव प्रातः अपि मोक्षविषये चर्चा सन्दर्भे उक्तं कर्मकारणेन मोक्षं न भवति कर्मकारणेन मनशुद्धिः भवति कर्मणा मनशुद्धिः भवति मनशुद्धिकारणेन तस्य भक्तिः भवति अथवा तत्र ज्ञानं तस्मिन् ज्ञानं सम्भवति ज्ञानमित्यपि अर्थभेदः अस्ति वयं यदि ज्ञानमिति वदामः तत्र ज्ञानं यदा सम्भवति तत् मोक्षमेव वस्तुतः मोक्षम् इत्युक्ते किम् अज्ञानस्य गमनमेव किल अज्ञानस्य यदा ज्ञानेन आवृतमस्ति लोकेपि तथैव वर्तते किल सतिज्ञाने अज्ञानस्य निवृत्तिः अज्ञानम् इत्युक्ते किं बन्धः संसारः सतिज्ञाने ज्ञाने सति अज्ञानस्य निवृत्तिः यदा लैट् आगच्छति चेत् तत्र अन्धकारः निवर्त्यते ज्ञाने सति अज्ञानस्य निवृत्तिः अज्ञानम् इत्युक्ते संसारः संसारस्य निवृत्तिर्कदा भवति ज्ञाने सति भवति तत् अन्वयव्यतिरेकः तर्हि यदि संसाराश्रमे गृहस्पति यदि धर्मानुष्ठानं क्रियते तर्हि तस्य मोक्षः कदा तदा न भवति संसार इत्युक्ते गृहस्थाश्रमम् इत्येव अर्थः अस्तु अङ्गीकुर्मः अत्र भवन्तु अस्तु चतुर् आश्रमः अपि यथा ब्राह्मण क्षत्रिय शूद्र वैश्य अपि स्वीकर्तुं शक्नुमः बाल गृहस्थ वानप्रस्थ सन्यास इत्यपि स्वीकर्तुं शक्नुमः संसारस्य निवृत्तिः कदा भवति सति ज्ञाने ज्ञाने सति निवृत्तिर्भवति तर्हि ज्ञानप्राप्तिः एव मोक्षस्य एतद् वयं कुर्मः तर्हि तत् ज्ञानं भिन्नैः जनैः भिन्नैः प्रकारैः तद् प्राप्स्यते तर्हि तत् ज्ञानं कीदृशं ज्ञानम् एकमेव वा अथवा भिन्नं ज्ञानम् एकमेव ज्ञानं द्वयं नास्ति निश्चयेन ज्ञानं तु एकमेव सत्यं तु एकमेव भवेत् सत्यमेव किन्तु भिन्नभिन्नमार्गाः अत्र वाक्यमस्ति किल एकं सत् तत्र बहुधा वदामि किमर्थमित्युक्ते परन्तु यदा वयं एतादृशं कुर्मः तर्हि सामान्यं प्रथमं दृष्ट्वा अनन्तरं तत् वेदं न द्रष्टुं शक्नुमः बहुधा वदन्ति बहुधा परन्तु कतिचन तु न वदन्ति वदन्ति इति ज्ञानमेकम् इत्यत्र ज्ञानम् एकम् इत्यत्र भिन्नभिन्न आचार्याणां मतेपि नास्ति संशयः तेषां मतेपि संशयः नास्ति ज्ञानम् एकम् इत्येव स्वीकुर्वन्ति अस्तु तर्हि अज्ञानिनाम् इदानीं का अवस्था हिरण्मयेन पात्रेण सत्यस्य इदं मुखं तद् उद्घाटनीयम् अज्ञानं गच्छेत् इत्यर्थः अतः एव अस्मिन् लोके जनसंख्या वर्धते किम् एवं चर्चा साम्प्रतम् अहं श्री पद्मकुमार महोदय अत्र राष्ट्रनिर्माणे संस्कृतस्य साहाय्यम् इति विषयं किञ्चित् वक्तुम् आदरणीय
अध्यक्षवताम् एतस्य मेलनस्य आयोजकानां पुरतः सविनयं प्रणम्य स्वामिनां पुरतः सविनयं प्रणम्य कानिचन वाक्यानि वक्तुमिच्छामि। मम विषयः अस्ति राष्ट्रनवोत्थाने संस्कृतस्य स्थानं। राष्ट्रनवोत्थानम् इत्युक्ते भारतस्य विषये अहं विचिन्त्य एतत् वदन्नस्मि। वस्तुतया राष्ट्रम् इत्युक्ते किम्? राष्ट्रस्य अस्मिता का? केवलं भूप्रकृतिदृष्ट्या वयं राष्ट्रम् इति वदामः वा, अथवा तद् विहाय अन्यत् किमपि राष्ट्रपदे अथवा राष्ट्रम् इति वयं व्यवहरामः तस्मिन् अस्ति वा इति चिन्तयामः चेत् अहं चिन्तयामि राष्ट्रस्य आधारः संस्कृतिः अस्ति। कल्चर् इति वदामः वयं। संस्कृतिं विना वयं राष्ट्रस्य रूपकल्पनां कर्तुं न शक्नुमः। एवं चिन्तयामः चेत् राष्ट्रस्य पुनर्निर्माणम् अथवा पुनर्निर्माणस्य आवश्यकता नास्ति, राष्ट्रस्य नवोत्थानं करणीयम् इत्युक्ते तत्र संस्कृतेः पुनरानयनं करणीयम्। तत्र संस्कृतेः क्षयः जातः अस्ति उत न इति वयं चिन्तयामः चेत् अद्य प्रातःकालतः वयम् अत्र शृणुमः भिन्नभिन्नविषयेषु चर्चा। सङ्गीतस्य विषये श्रुतवन्तः, वेदान्तस्य विषये श्रुतवन्तः, काव्यविषये श्रुतवन्तः। यदा अहं तत्र उपविश्य चिन्तयन् आसम् एकैकस्य श्रवणसमये अवगन्तुमपि अस्माकं सामर्थ्यं नास्ति। अवगमनम् इत्युक्ते यदा उदाहरणार्थं यदा महोदयेन प्रातःकाले मोक्षविषये तेन उक्तं तत्रत्य शास्त्रार्थविचारः अद्य वयं राष्ट्रमिति वदामः अथवा वयं भारतीयाः इति वदामः, तेषु कति भारतीयाः अवगच्छन्ति? केवलं पुस्तकं पठति इति अर्थे न वदामि। समानमेव सङ्गीतस्य विषये मुद्दुस्वामी दीक्षितस्य विषये यदा विवरणं कृतं तत्रत्य नवावरणपूजा, तत्रत्य तान्त्रिकांशाः, तस्य तन्त्रशास्त्रसम्बन्धः, विभक्तिसम्बन्धः, संस्कृतभाषायाः तत्रत्य योजनम्, एतत् कति जनाः अवगच्छन्ति? समानं काव्यस्य विषये भरतस्य एककथापात्रस्य विषये स्वीकृत्य यदा तया उक्तम्, एतस्य अवगमनसामर्थ्यम् अस्माकं हस्ततः गतम्। इत्युक्ते संस्कृतिः इत्युक्ते तत्रत्य जीवनधारा अस्ति, जीवनस्य एका परम्परा अस्ति संस्कृतिः। वयं तस्य विशकलनं कुर्मः चेत् आचाराणां समूहः भवति संस्कृतिः, संस्कारः। एकैक आचारः न केवलं, बहूनाम् आचाराणाम् अनुष्ठानेन संस्कृतिः भविष्यति। यदा संस्कृतेः नाशः भवति तद्वयं चिन्तयितुं शक्नुमः, एकैकसंस्कारः गच्छति। कथमित्युक्ते अक्षराणां समूहेन पदं भवति, पदानां समूहेन वाक्यं भवति, वाक्यानां समूहेन भाषा भवति, वयं व्यवहरामः। समानमेव आचाराणां करणेन अथवा तेषां पालनेन अनुष्ठानेन संस्कृतिः भवति। सा संस्कृतिः राष्ट्रस्य निर्माणं करोति, समग्रराष्ट्रं तस्यां संस्कृत्यां जीवति। यथा राष्ट्रस्य नाशः करणीयः इति केचन अध्ययनं कृतवन्तः, ते अवगतवन्तः राष्ट्रस्य नाशनं करणीयम् इत्युक्ते तत्रापि वैशिष्ट्यं स्यात्। वयं विश्वं पूर्णम् एकं गृहम् इति पश्यामः चेत्, एकं कुटुम्बम्, एकं गृहम् अथवा एकं भवनम् इति पश्यामः चेत्, गृहे भारतगृहेषु पृथक् पृथक् प्रकोष्ठाः भवति, पाकशाला भवति, अनन्तरं पूजागृहं भवति, अनन्तरम् अतिथिप्रकोष्ठः भवति, भिन्नभिन्नप्रकोष्ठाः भवन्ति। समानमस्ति, समग्रं विश्वम् एकं गृहम् इति वयं चिन्तयामः चेत् तत्र पूजाप्रकोष्ठस्य स्थानमस्ति भारतस्य स्थानम्। आध्यात्मिकविषये, संस्कृतिविषये अद्यापि विश्वे सर्वे भारतं पश्यन्ति।
अन्यविषयेषु भारते किमपि नास्ति इति मम कथनं न, अन्यविषयेषु अपि सन्ति, किन्तु भारतस्य आध्यात्मिकविषये सर्वत्र आदरः अस्ति, सर्वे अपि इच्छन्ति। वयं तस्मिन् विषये यदा अध्ययनं कुर्मः, भारतम् इति यत् राष्ट्रमस्ति, भारतस्य या संस्कृतिः अस्ति, अहं चिन्तयामि सा संस्कृतिः आध्यात्मिकसंस्कृतिः अस्ति। यदा भारतीयाः आध्यात्मिकसंस्कृतिं त्यक्तवन्तः अथवा उपेक्षां कृतवन्तः, तदा भारतस्य ह्रासः जातः, भारतस्य ह्रासस्य आरम्भः ततः। तस्य बहुविधकारणानि सन्ति, मया वक्तव्यं नास्ति। 1,000 वर्षाणां वैदेशिकानां निरन्तरपरिश्रमः तत्र नाशनार्थम्। 800 वर्षाणि मुघल् शासने, 200 वर्षाणि इंग्लिश शासने, आहत्य 1,000 वर्षाणां निरन्तर आघात अनन्तरमपि लोके या कापि संस्कृतिः तिष्ठति चेत् भारतीयसंस्कृतिः, अन्य कापि संस्कृतिः नास्ति। पश्यतु, मेसोपोटामियन् संस्कृतिः, मायन् संस्कृतिः, अत्रापि रेड् इण्डियन् शासनं कुत्र, तान् द्रष्टुमपि न शक्नुमः वयं। यत्र कुत्रापि तत्रत्य संस्कृतिः नष्टा, किन्तु वयं यदा अध्ययनं कुर्मः, एतस्याः संस्कृतेः नाशाय ते कथं प्रयत्नं कृतवन्तः, सः एव मम विषयः। तदर्थं ते अत्युत्तमम् उपकरणं ते चितवन्तः, संस्कृतस्य नाशः करणीयः। संस्कृतस्य नाशं करोति, संस्कृतेः नाशः भवति। कारणं किं? वयम् उदाहरणत्वेन वदामः, संस्कृतम् एकं पात्रमस्ति, पात्रं विना दुग्धमस्ति इति चिन्तयतु। संस्कृतिः दुग्धमस्ति, क्षीरमस्ति, तद् दुग्धं पात्रं विना कुत्र स्थापयामः? पात्रमेव नष्टं करोति चेत्, अद्य अस्माकं सा एव परिस्थितिः अस्ति। अस्माकं संस्कृतिः कुत्र अस्ति इति वयम् अध्ययनं कुर्मः, तस्मिन् विषये अस्माभिः अधिकम् अवगमनं प्राप्तव्यम्। इत्युक्ते कुत्र अस्ति संस्कृतिः? अस्माकं ग्रन्थेषु। अत्रापि चर्चायां वयं श्रुतवन्तः, कुत्रापि संशयः भवति, वेदेषु, उपनिषत्सु, पुराणेषु, आगमेषु, शास्त्रेषु, तत्र अस्माभिः दर्शनं करणीयं, तत्र गत्वा तस्य अध्ययनं करणीयं, संस्कृतेः यथार्थ अवगमनाय। अद्वैतं भवतु, विशिष्टाद्वैतं भवतु, अथवा द्वैतं भवतु, कुत्रापि ज्ञानस्य कापि चर्चा भवतु, शास्त्रेषु अस्माभिः अध्ययनं करणीयं, शास्त्राध्ययनं करणीयं। किन्तु शास्त्राध्ययनं करणीयम् इत्युक्ते अस्माकं संस्कृतभाषाविषये संस्कृतं न जानाति चेत्, अद्य भारतस्य स्थितिं पश्यतु, 100 कोटि भारतीयाः सन्ति, 100 कोटि जनाः, 100 कोटि जनानां मध्ये संस्कृतं स्वीकृत्य पठित्वा अर्थम् अवगच्छति इति, अथवा संस्कृतेन वक्तुं शक्नुवन्ति इति 1% जनाः अपि न सन्ति। वेदाः कुत्र, उपनिषदः कुत्र, पुराणानि कुत्र? सर्वस्यापि भाषान्तरं पाठयति चेत् किं प्रयोजनं? भाषान्तरं पाठयति किञ्चिदपि प्रयोजनं नास्ति इति अहं न वदामि, किन्तु किं भवति? केवलम् उदाहरणत्वेन भगवद्गीतां स्वीकरोतु, भगवद्गीतायां केवलं 700 श्लोकाः एव। एकः गीताध्ययनं कृत्वा संस्कृतज्ञानं, सामान्यसंस्कृतज्ञानं पर्याप्तं। सामान्यसंस्कृतज्ञानेन गीतायाम् एकः साधनां करोति चेत्, सः गीतायाः अन्ते किमस्ति इति सः अनुभवति, अवगच्छति, सः ज्ञानं प्राप्नोति। किन्तु अद्य का स्थितिः अस्ति? अद्य जनाः ट्रान्स्लेशन् स्वीकृत्य पठन्ति। अद्य पर्यन्तं भगवद्गीतायाः 200 भाष्यानि सन्ति। 200 जनाः, शङ्कराचार्य भगवत्पादैः यद् ज्ञानमार्गेण मुक्तिः इति उदाहरणानि कुतः उदाहृत्य दत्तं, समानपुस्तकस्य बालगङ्गाधरतिलकः लिखितवान्, कर्मणा भवतः
मोक्षम् इत्युक्ते सः कर्मस्य आधारेण सम्पूर्णगीतायाः व्याख्यानं कृतवान्। द्वैतिनः अपि कृतवन्तः, अद्वैतिनः अपि कृतवन्तः, सर्वे येषां भगवति विश्वासः नास्ति। कोवूर् इति एकः MT कोवूर् इति एकः ईश्वरविश्वासः भगवति विश्वासः एव नास्ति, सः अपि भगवद्गीतायाः व्याख्यानं कृतवान् अस्ति। अहं किमर्थम् उक्तवान्, स्वयं वयं यदा न जानीमः न अवगच्छामः वयं भाष्यान् दृष्ट्वा दूरं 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 गच्छामः। यत् सत्यमस्ति सत्यं बहु समीपे अस्ति, सत्यं बहु सरलमस्ति, किन्तु तस्य व्याख्यानानि वयं दृष्ट्वा अग्रे अग्रे गच्छामः चेत् वयम् अवगन्तुमेव न शक्नुमः। किम् अभवत्, जनानां समीपतः सामान्यजनानां समीपतः राष्ट्रस्य शक्तिः कुत्र अस्ति, ततः संस्कृतं गतं, ततः संस्कृति गता, तेन अस्माकम् आचाराः गताः, राष्ट्रस्य अपि अद्यतनस्थितिं वयं जानीमः, राष्ट्रं कुत्र अस्ति। कस्मिन् अपि विषये अगाधतया धर्म आधारेण चिन्तनीयमिति जनानां मनसि नास्ति इत्युक्ते तस्य कारणं तेषां समीपतः संस्कृतेः च्युतिः जाता। तस्य प्रधानं कारणम् अहं चिन्तयामि संस्कृतं तेषां समीपतः गतं। संस्कृतं केवलम् एका भाषा नास्ति। यदा अस्माकम् अन्यभाषाः सन्ति, इंग्लिश भाषा अस्ति, हिंदी भाषा अस्ति, तेलुगु अस्ति, तमिळ् अस्ति अथवा कन्नड भाषा अस्ति, भिन्न भिन्न भाषाः सन्ति। एवं केवलं परस्पर व्यवहाराय एक सामान्य भाषा न, संस्कृतभारती प्रथमं तत् पाठयति, मम नाम भवतः नाम इति पाठयति। किमर्थं? संस्कृतं केवलं तत्र सम्भाषणार्थं न, संस्कृतभारती सम्भाषणमाध्यमेन किमर्थं संस्कृतं पाठयति इत्युक्ते अस्माकं जीवने संस्कृतं भवेत्। यदा जीवने संस्कृतं भवति संस्कृतस्य संस्कृतिः अपि अस्माकं जीवने भवति। कथं तत्? यदा एकः भक्तः, रामस्य भक्तः इति चिन्तयतु, अथवा देव्याः भक्तः, कस्यापि भक्तः प्रथमम् एकमन्त्रं स्वीकरोति, गुरुपदेश परम्परया सः एकमन्त्रं स्वीकरोति, वैखरी रूपेण सः मन्त्रं प्राप्नोति। यद् वैखर्य प्राप्नोति अक्षरलक्षं मन्त्रजप यदा करोति वैखरी गत्वा किं भवति? मध्यमा भवति। मध्यमायां सः बहुकालं साधनं करोति, मध्यमा पश्यन्ति भवति। पश्यन्ति मध्ये अपि बहुकालं साधनं करोति, सः पर इति शब्दस्य यद् आधारः अस्ति, शब्द ब्रह्म इति व्याकरणे अपि तस्य उल्लेखनमस्ति, तस्य अनुभवः भवति। वैखरी रूपेण प्राप्य सः शब्दद्वारा ब्रह्मानन्दं यदा अनुभवति तस्य कारणं तस्य मन्त्र उच्चारणमस्ति। तत् प्रथमं सोपानं किं? मन्त्रजपं करणीयं, तेन पुनः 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 चाण्टिङ्ग् करणीयं। समानमस्ति वयं संस्कृतेन सम्भाषणं कुर्मः। किमर्थं संस्कृतेन सम्भाषणं करणीयं? यदा अस्माकं एतस्य संस्कृत सम्भाषण अभियानस्य आन्दोलनस्य आरम्भकर्तृषु अन्यतमः अस्ति चमू कृष्णशास्त्री महोदय। सः वदति सर्वदा संस्कृतेन सम्भाषणम् इत्युक्ते होमियोपति गुलिका इव अस्ति। होमियोपति गुलिका द्रष्टुं सर्षपः इव लघु भवति, किन्तु गुलिकां खादति चेत् रोगस्य मूलोत्पाटनमेव करोति। संस्कृत सम्भाषणम् इति शृणोति सामान्यम् इति चिन्तयामः, किन्तु अहं मम जीवने अनुभवामि, गत 20 वर्षेभ्यः अहम् एतत् कार्यं कुर्वन् अस्मि। अहं पश्यामि संस्कृत सम्भाषणेन, सम्भाषणद्वारा संस्कृतभाषायाः वर्धनं, संस्कृतभाषाद्वारा अस्माकं संस्कृतेः प्रचारः। अहं 6 मासेभ्यः पूर्वम् अहम् अमेरिकाम् आगतवान्। अहं चकितः वस्तुतया। अमेरिकायां कोणे कोणे न्यूनातिन्यूनं 100 स्थानेषु सम्भाषणद्वारा संस्कृतपाठनं चलति, सप्ताहे एकवारम्। एतावन्तः जनाः संस्कृतम् इच्छन्ति, तेषाम् अन्तरङ्गे संस्कृतम् अस्ति,
तस्य पुनरानयनाय एकः मार्गः एव संस्कृतेन सम्भाषणं। वयं संस्कृतेन न कुर्मः चेत् किं भवति? अहम् एकं लघु हास्यकणिकां स्मरामि। पूर्वम् एकः महिषवैद्यस्य समीपं गतवान्। महिषवैद्यस्य समीपं गत्वा महिषस्य ज्वरः जातः। तस्मात् वैद्यस्य समीपं गत्वा सः औषधं प्राप्तवान्, गुलिकां प्राप्तवान्। तदा सः पृष्टवान्, मनुष्यः चेत् गुलिकां गिलति, किन्तु महिषः गुलिकां न गिलति किल, किं करोति इति पृष्टवान्। वैद्यः एकम् उपायम् उक्तवान्, भवान् गुलिकाम् एकनलिकायाम्, एक पैप् मध्ये एकनलिकायां स्थापयतु, नलिका महिषस्य मुखे स्थापयतु, फू इति एकं करोतु, गुलिका महिषस्य अतः गच्छति, रोगः गच्छति इति। एषः महापुरुषः गृहं गतवान्, गुलिकां नलिकायां स्थापितवान्, नलिकां महिषस्य मुखे स्थापितवान्। यदा सः फू कृतवान् ततोपि पूर्वं महिषः फू इति कृतवान्। किमभवत्? गुलिका तस्य अधः। किमर्थम् उक्तवान्? अस्माभिः अपि चिन्तनीयं, वयं संस्कृत्याः प्रचाराय, संस्कृतेः प्रचरणार्थं वयं बहु प्रयत्नं कुर्मः। यदा वयं बहुकाले इंग्लिश द्वारा दद्मः, अन्यद्वारा दद्मः, तेन मार्गेण शक्यते, एतेन मार्गेण शक्यते इति विचिन्त्य गुलिकां वयं स्थापयामः। अद्यतनस्थितिं वयं पश्यामः चेत् गुलिका अत्रैव गच्छति वा? तस्मात् मूलं कुत्र अस्ति, मूलरोगः कुत्र अस्ति, तत् अस्माभिः चिन्तनीयम्। अहं समापयामि, समयः अपि अभवत्। एकमेव उदाहरणम् अस्माकं नेत्रयोः पुरतः अस्ति, हीब्रू भाषायाः नवोत्थानं। ते कथं कृतवन्तः? तेषां हस्ते एकं राष्ट्रमपि न आसीत्। 2,000 वर्षाणि एक भूविभागः तेषां नास्ति। ते लोके सर्वत्र भिन्न भिन्न प्रदेशेषु, भारते अपि प्रतिराज्यं केचन आसन्, किन्तु सर्वत्र बन् यहूदा इति एकः टर्म् ऑफ द प्रोफेट इति एकं पुस्तकमस्ति। तत्र तेन सविस्तरं वर्णितमस्ति कथं सः हीब्रू भाषायाः प्रचारं कृतवान्। तेषां समानविश्वासः आसीत्, तेषां सांस्कृतिकभाषा अस्ति हीब्रू भाषा। सर्वैः हीब्रू भाषायाः अध्ययनं करणीयम्। ते हीब्रू भाषायाः प्रचारं कृतवन्तः, बहवः तदर्थं जीवनं समर्पितवन्तः, सर्वे हीब्रू भाषां पठितवन्तः। यदा इस्रायेल् इति एकराष्ट्रं ते प्राप्तवन्तः, विश्वस्य सर्वस्थानतः जनाः तत्र आगतवन्तः। ते सर्वे मिलित्वा अद्य पश्यतु, तेषां कुत्र कुत्र स्थानं, कन्नडदेशे अहं न जानामि, अमेरिका मध्ये अहं पश्यामि, सर्वेषु स्थानेषु अत्युत्तमस्थानेषु विराजन्ते। कथं? तेषां संस्कृत्याः विषये तेषाम् अभिमानं, तदर्थं जीवनस्य समर्पणम्। अस्माभिः अपि चिन्तनीयम्, अस्माकं संस्कृतेः प्रचारः करणीयः, अस्माकं संस्कृतेः नवोत्थानं करणीयम्, अस्माकं राष्ट्रस्य नवोत्थानं करणीयम्। अस्माकं राष्ट्रस्य नवोत्थानाय प्रथमसोपानमस्ति, एतदेव अन्तिमं सोपानम् इति अहं न वदामि, प्रथमं सोपानमस्ति संस्कृतस्य, संस्कृतभाषायाः, संस्कृतस्य प्रचारः करणीयः। सर्वेषां मुखे संस्कृतं भवेत्, सर्वेषां गृहे संस्कृतं भवेत्। यदा मुखे संस्कृतं भवति, यदा गृहे संस्कृतं भवति, यदा ग्रामे संस्कृतं भवति, यदा नगरे संस्कृतं भवति, स्वयमेव राष्ट्रस्य निर्माणं भविष्यति। तद् अनतिविदूरमपि नास्ति, असाध्यमपि नास्ति। कारणं हीब्रू, अहम् उदाहरणम् उक्तवान्। किमर्थं हीब्रू उदाहरणं? संस्कृतस्य उदाहरणं स्वीकरोतु। संस्कृतमपि वयम् अद्य अवगन्तुं शक्नुमः। यत्र कुत्रापि वयं गच्छामः, संस्कृतं स्वीकृत्य गच्छामः, जनाः निश्चयेन इच्छन्ति। जनानाम् अन्तःकरणे यत्र कुत्रापि संस्कृतस्य उपरि इच्छा अस्ति। कथमस्ति तद्? अग्नेः उपरि भस्म आगतः इव अस्ति। यदा पाकशालायां बहुकालं वयं काष्ठस्य उपयोगं न कुर्मः चेत् अग्नेः उपरि भस्म आगच्छति। यदा भस्म आगच्छति तदानीं किं भवति? प्रकाशः बहिः न आगच्छति। किन्तु किं करणीयं? मन्दम् एक फूत्कारं करोतु, एक फू इति करोतु, भस्मः अपसृतः भवति, भस्म गच्छति।
यदा भस्म गच्छति स्वयमेव प्रकाशः बहिरागच्छति। मम अपि विश्वासः अस्ति सर्वेषाम् अन्तरङ्गे संस्कृतम् अस्ति, एषा संस्कृतिः अपि अस्ति, किन्तु आच्छादितमस्ति। बहुकालपर्यन्तम् उपयोगं न कृतवन्तः, तत्र जीवनं नास्ति। तस्मात् चैतन्यम् अस्ति चेदपि जडवत् दृश्यते। तस्य चैतन्यस्य आविष्कारः करणीयः। तस्य जडस्य अस्माभिः तत्र विद्यमान जडं न तद् तत्र विद्यमानस्य चैतन्यस्य आविष्कारः करणीयः। सः एव पाठयति इति वदति। अस्माकं संस्कृतभाषायां पाठयति इति निजन्तमस्ति किल, पठितुं प्रेरयति इत्येव क्रियापदमपि। वयं संस्कृतं पाठयामः इत्युक्ते तस्य अर्थः कः? अहं संस्कृतं स्वीकृत्य अन्येकस्य मस्तके स्थापयामि इति न। तस्य अन्तरङ्गे विद्यमान संस्कृतस्य प्रकाशनं करणीयम्। स्वामी विवेकानन्देन 150 वर्षपूर्वम् अत्र आगत्य 150 वर्षेभ्यः पूर्वम् अमेरिकाम् आगत्य तेन उक्तम् एजुकेशन् इत्युक्ते किम्, विद्याभ्यासः इत्युक्ते किम्? स्वत्वस्य आविष्कारः एव विद्याभ्यासः। स्वस्मिन् किम् अस्ति, स्वत्वम् इति यदस्ति, स्वस्य अस्मिता, तस्य आविष्कारः करणीयः। तस्य आविष्कारं विना अन्यत् किमपि करोतु तस्य नाम विद्याभ्यासः इति नास्ति, अन्य किमपि आभासः अस्ति। अभ्यासः इत्युक्ते पुनः पुनः प्रयत्नः। तत्र अस्माभिः अस्माकं क्षेत्रे अस्माकं राष्ट्रस्य नवोत्थानाय प्रयत्नः करणीयः इत्युक्ते अस्माकं संस्कृतेः पुनरानयनाय प्रयत्नः करणीयः। अस्माकं संस्कृतेः पुनरानयनाय अस्माकं ग्रन्थाणां पुनर्जीवनं करणीयम् इत्युक्ते वेदाः, उपनिषदः, आगमाः, शास्त्राणि, अनेक ग्रन्थाः, काव्यानि, नाटकानि, सङ्गीतं स्वीकरोतु, नाटकं स्वीकरोतु, यस्मिन् कस्मिन्नपि विषये स्वीकरोतु, अनेक ग्रन्थाः। अद्य सर्वे ग्रन्थाः कुत्र? सर्वं स्थापयित्वा वयम् आदरेण अद्यापि पूजां कुर्मः, किन्तु पूजां कुर्मः चेत् न पर्याप्तं। संस्कृतभारत्याः एक लघुपरिश्रमः जनाः एतान् ग्रन्थान्, एतेषु ग्रन्थेषु विद्यमान जीवनशैली तेषां जीवने आनयेयुः। मन्दं मन्दम् उपनिषद् अनुसृत्य वेदानाम् अनुसरणेन ते जीवनं कुर्युः। तेषां जीवने भारतीय संस्कृतिः तेषां जीवनेन ते प्रसारयेयुः। यदा एकस्य पुष्पस्य विकासः भवति, स्वयमेव पुष्पं यत्र विकसति तत्र स्वयमेव द्विरेफाः अथवा भ्रमराः स्वयमेव तत्र आगत्य तस्य मधुं स्वीकुर्वन्ति। वयमपि अस्माकं संस्कृत्यनुसृतं वयं यत्र कुत्रापि भवामः लोके विश्वे, वयं तत्र स्वजीवनेन अस्माकं संस्कृत्याः प्रकाशनं कर्तुं शक्नुमः चेत् अस्माकं राष्ट्रस्य स्थानं यदा पूर्वं विश्वगुरुस्थाने आसीत् पुनः अपि वयं तस्मिन् स्थाने अस्माकं राष्ट्रम् उपावेशयितुं वयं शक्नुमः। तदर्थं प्रथमं कार्यमस्ति, प्रथमं कारणमस्ति अस्माकं सर्वेषां मुखे संस्कृतम् आगच्छेत्। वयं संस्कृतेन सरलया भाषया अत्यन्त सामान्यरीत्या अन्येषां हृदये आकर्षणं भवेत्, तादृशरीत्या अन्येषाम् आनन्दः भवेत् संस्कृतं श्रुत्वा। तादृशस्य संस्कृतस्य आनयनाय अस्माभिः प्रयत्नः करणीयः। तेन संस्कृतद्वारा अस्माकं राष्ट्रस्य नवोत्थानं कर्तुं शक्नोमि इति अहं चिन्तयामि। जयतु संस्कृतम्। लघु प्रश्नः अस्ति यत् हीब्रू भाषा वादिनः यत्किमपि चिन्तयन्ति तत् अस्माकं भाषा श्रेष्ठा इति, वयं श्रेष्ठाः सन्ति इति, तत् चिन्तनं नास्ति इति भारतीयेषु। अतः अहं निवारणं कथम् इति यत् संस्कृतं बोधयामः परन्तु चिन्तनं नास्ति चेत् इति, बहिः श्रेष्ठा इति चिन्तनम् अस्ति चेत् यदि कतिचन जनेषु
तत् निवारणार्थं कथम् इति यावत् तत् चिन्तनम् अस्ति तावत् अग्रे गन्तुं किञ्चित् संख्यावर्धनं कर्तुं दृष्टं किल। अहं चिन्तयामि अस्माकम् अपि जनानाम् अन्तरङ्गे सः विचारः अस्ति, सम्पूर्णतया नास्ति इति न, किन्तु तस्य कारणानि मया उक्तानि किल। 1,000 वर्षाणां निरन्तरपीडनम् इत्युक्ते सामान्यं न। वयम् एकस्मिन् दिने तद् विस्मर्तुं न शक्नुमः। बहु एकमेकम् उदाहरणं स्वीकृत्य पश्यामः चेत् कथं नाशं कृतवन्तः इति वयम् अवगन्तुं शक्नुमः। किन्तु अद्य अपि 80% जनानामपि अन्तरङ्गे सः विचारः अस्ति, किन्तु कथम् अस्माभिः तेषां सामीप्यं करणीयं, कथम् अप्रोच् करणीयं, कथं तेषां समीपं गन्तव्यम् इत्येव चिन्तनीयं। तद् नास्ति इति न, निश्चयेन अस्ति, किन्तु कालः आवश्यकः, किञ्चित् समयः भवति, क्षमा आवश्यकी। भवत्या उक्तमपि सत्यं, अत्रत्य भेदः अस्ति। अहं किञ्चित् एक उदाहरणार्थं तत् स्वीकृतवान्, तत्र भेदमपि अवगच्छामि, निश्चयेन भेदः अस्ति एव। तर्हि अस्मिन् प्रयासे आधुनिकशब्दानां कृते संस्कृतशब्दानां पर्यायाः इति आवश्यकः। तर्हि तदर्थं किञ्चित् प्रयत्नं सञ्चलति। प्रयत्नः प्रचलति। तत्र शब्दशाला इति एक प्रोजेक्ट् अस्ति। तत्र नूतनपदानां कृते, इत्युक्ते नूतन आङ्ग्लभाषायां विद्यमान अथवा सैन्स् मध्ये विद्यमान पदानां निर्माणार्थं प्रयत्नः चलति। तत्रापि तेषां पद्धतिः अपि उत्तमपद्धतिः अस्ति। इदानीम् एकं पदं वयं प्रेषयामः, इङ्ग्लिश् मध्ये एकं पदं प्रेषयामः, तस्य संस्कृतं किम् इति। इदानीं पदं नास्ति चेत् ते किं कुर्वन्ति इत्युक्ते अद्य विद्यमान बहूनां पण्डितानां कृते प्रेषयन्ति। इत्युक्ते भारते एव भिन्नभिन्नस्थानेषु प्रादेशिकभेदाः भवन्ति किल, पदानि सर्वस्थानतः पदानि स्वीकुर्वन्ति, अनन्तरं ततः एकपदं ते सेलेक्ट् कुर्वन्ति। तत्र पुराणेषु अथवा उपनिषत्सु अन्यत्र कुत्रापि तादृशानि पदानि पूर्वम् उपयुक्तानि चेत् तदेव स्वीकुर्वन्ति। उदाहरणार्थम् उपसेचनम् इति पूर्वं चट्नी इति अर्थे किं वदामि, चट्नी इति अर्थे उपसेचनम् इति पदं यदा वयं व्यवहारस्य आरम्भं कृतवन्तः तस्मिन् समये न आसीत्। तदा पुनः वयं दृष्टवन्तः उपनिषत्सु एतस्य प्रयोगः अस्ति, उपसेचनम् इति अस्ति किल, तस्मादेव चट्नी इति ततः वयं निर्मित अवलेहः पिक्कल् इति अवलेहः इत्यस्य। आयुर्वेदे लेह्यम् इति अस्ति, लिठति इति कारणेन लेह्यम् इति प्रयोगः अस्ति। तत्रापि वयं तदेव कुर्मः, पिक्कल् अपि तादृशं शास्त्रीयरीत्या एव ते प्रयत्नं कुर्वन्ति। भ्रातृ महोदय साधु प्रयोगः कृतः ऐस्क्रीम् कृते पयोहिमो इति साधु अस्ति। तत्रैव पयोहिमम् अनन्तरं साम्प्रतं स्वामी प्रकाशानन्दः अत्र विद्यते। तत् भवान् अत्र हिन्दूमन्दिरे स्थितः सितम्बर् मासे भवति। वयमपि उक्तितः भवान् अत्र आगतः। पश्चात् गीतापाठेन अस्माकम् उत्साहवृद्धिं करिष्यति। आगच्छतु भवान्। तत् पाठस्य संस्कृतरूपं तत् वेष्टनेषु वर्तते। पञ्चचतुर्थोऽध्यायः।
सभापति महोदयः, आदरणीय डॉक्टर महोदयः, सर्वेषां विद्वान् महोदयाः, संस्कृत भाषा सर्वोपरि भाषा। गीता, महाभारत, भीष्म पर्व, ये एकेनंद शाखामस्वस्कं प्राप्तव्यं छंदांसि यस्य पर्णानि यस्तं वेदवित् ततश्चोदं तस्य शाखा गुणप्रबद्धा विषयप्रवादा ततश्चूरानुसंतानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो चादि च संप्रतिष्ठा अस्वत्थमेनं सुगूढमूलं सिंहसत्ते दृढेन चित्वा ततः पदं तत्परमार्गतव्यं समर्पितानुबद्धं तुमेव तमेव चाद्यं पुरुषं प्रपद्ये तत्प्रवृत्ति प्रसुता पुराणी निर्माण मोहाजित संगोष आध्यात्म नित्याभिनिवृत्तिकामं द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैः गच्छन्ति मूढा पद्मभ्यं तत् न तद्भासते सूर्यस्यानुकूलभावकैर्वत् निवर्तन्ते तत्तां परमम् भवैवांसो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि प्रसरति शरीरं यद्वाप्नोति प्रतिस्राग्रहितानुसंयाति वायुर्बन्धान्निवास्य श्रोत्रं चक्षुस्पर्शनं चक्षुर्घ्राणमेव च अधिष्ठाय मनुष्यान् विषयान् पश्येवति उत्कामन्तं भुञ्जानं वा गुणान्वितं विमूढानां पश्यन्ति ज्ञानचक्षुषा पुनश्चैव पश्यन्तानि मन्यस्थितं यतन्तोक्त्यकृतात्मानो नैनं पश्यन्ति इदात्मकं भाषणे चन्द्रमसि चाग्नोत्तप्ते विद्यमानं रामाविश्यन्ति भूतानि धार्यां हेमूषा पुष्णां चोषधि सर्वाश्रमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणानां देहमास्ता प्राणापान समायुक्ता प्रजापतिं सर्वस्य चाहनिष्ठो मतस्मृतज्ञानमपोहनं च वीरैः सर्वैः वेदवेद्यो वेदान्तकृत वेदविदेव च गावो पुरुषो लोके क्षरेव च क्षर सर्वाणि भूतानि कूटस्थो क्षर उच्यते उत्तमः पुरुषस्वर्ण्य परमात्मे त्वदायते लोकप्रमाप्स्य भक्तैश्वरा यस्मात् सर्वकीतो हम चराचरं चोत्तमा तोस्मि लोके वेदिता पुरुषोत्तमा यो मामेव समूलो जानाति पुरुषोत्तमं स सविद्वान् सर्वभावेन भावते इति गुह्यतम शास्त्रमेव उक्तं नायनः एतद्बुद्धौ वर्तमानस्यात् ओम इदं पुनः प्रश्न विद्यते अद्य या संस्कृत भाषा नवृत्ति हिंदी में उत्तर दें। हाँ हिंदी में तो प्रश्न ये है कि मत्तः स्मृति ज्ञान अपूर्णं च जी अपूर्णं च तर्हि भगवान् कथयति जी यत् भगवतः एव स्मृति जी पश्चात् अपूर्णमपि विस्मरणमपि वो भगवान को स्मरण भगवान जो है उसकी स्मृति दीर्घ है ईश्वर की स्मृति दीर्घ होती है पूर्वा उसमें काल विच्छेद नहीं होता उसका ज्ञान का इसलिए उसको अपूर्ण का है क्योंकि ईश्वर का जो ज्ञान है वो अपरिमित है ना इसलिए इसका प्रयोग यहाँ अपूर्णम च का प्रयोग किया है। कुछ भाष्यकार जो है ये कहते हैं कि ईश्वर से ही ज्ञान है और अपूर्ण भी। हाँ वो तो हुए लेकिन वो उसमें थोड़ा विरोध हो गया ना कि yes. ज्ञान जैसा अपूर्ण और ज्ञान जैसा हो गया। नहीं वो ऐसा है कि अब वो किसी चीज को कहने के लिए उसको थोड़ा विरोधाभास करना जरूरी पड़ेगा ना अगर वो इसको न कहेगा तो फिर उसको आगे कैसे बढ़ाएगा तो इसलिए अपोहनम च शब्द का प्रयोग किया तो अपगमनम हाँ। टीका में अन्य सन्ति अन्य प्रश्नाः हाँ कोई प्रश्न अभिप्रायाः वा
अथवा हिंदी सन्ति तर्हि सम्यक् उक्तिता